नियतिकृतनियमरहितां लादैकमयीमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमादधति भारती कवेर्जयति इति आचार्य मम्मटस्य काव्यप्रकाशग्रन्थे मङ्गलं पद्यमस्ति, यस्य अभिप्रायः अस्ति यत् कविः कवेर्भारतीं सर्वोत्कर्षेण स्थापयति। सा कीदृशी कवेर्भारती सर्वोत्कर्षेण राजते तत्र उच्यते या कवेर्भारती विलक्षणां निर्मितिं प्रकाशयति। विलक्षणां निर्मितिं विधत्ते तादृशी कवेर्भारती जयति। किमिदं वैलक्षण्यं निर्मितौ येन इयं विलक्षणा अस्ति, किमिदं वैशिष्ट्यं तत्र उच्यते चतुर्भिः विशेषणैः यत् इयं निर्मितिः नियतिकृतनियमरहिता अस्ति। नियत्याः ये असाधारणधर्मरूपाः नियमाः सन्ति तेभ्यः नियमेभ्यः इयं रहिता अस्ति। तन्नाम कवेः निर्मितौ काव्यरूपायां कोऽपि असाधारणधर्मरूपः नियमो न भवति। यस्य उदाहरणं वयम् अपारे काव्यसंसारे कविरेकः प्रजापतिः इत्यस्मिन् पद्ये द्रष्टुं शक्नुमः। द्वितीयं वैलक्षण्यमस्ति, इयं सुखमात्रस्वरूपा अस्ति। ब्रह्मनिर्मितीव अत्र सुखं दुःखं मोहश्च त्रयः न भवन्ति, केवलं सुखं भवति। अतः इयं तथा विलक्षणा अस्ति। पुनः यथा ब्रह्मनिर्मितिः उपादानादिकारणानां परतन्त्रा भवति, तथा कवेः निर्मिति उपादानादिकारण परतन्त्रा न भवति, केवलं कवि तत् प्रतिभा परधीना सती एव राजते। तदन्य कारणान्तर अपेक्षां न करोति, अतः अनन्य परतन्त्रा अस्ति। अन्तिमं तत्र वैलक्षण्यमस्ति, इयं नवरसरुचिरा अस्ति। शृङ्गारादयः ये प्रसिद्धाः नवरसाः सन्ति तैः नवरसैः इयं सुभगा अस्ति, अभिलषणीया मनोहरा अस्ति। इत्थं विशिष्टां निर्मितिं प्रकाशयन्ती या कवेर्भारती अस्ति, काव्यरूपा या भारती अस्ति, उत वाग्देवी या अस्ति, सा सर्वोत्कर्षेण राजते इति अस्य मङ्गलपद्यस्य अभिप्रायः अस्ति। तत्र भवन्तः जानन्ति मङ्गलाचरणस्य त्रैविध्यं संस्कृतवाङ्मये प्रसिद्धमस्ति। आशीर्वादात्मकं मङ्गलं, वस्तुनिर्देशात्मकं मङ्गलं, पुनः तृतीयं नमस्कारात्मकं मङ्गलं। तत्र इदं मङ्गलं भवन्तः जानीयुः नमस्कारात्मकं मङ्गलम् अस्ति। यद्यपि अस्मिन् पद्ये साक्षात् नमः पदस्य प्रयोगः नास्ति, यथा कौमुद्यामस्ति मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च इत्यादिवदत्र साक्षात् नमः शब्दस्य प्रयोगः नास्ति। तथापि वयं वृत्तिशास्त्रेण ज्ञास्यामः यदत्र कविः सरस्वतीं प्रति प्रणतः अस्ति इत्येव व्यज्यते अर्थः। अस्तु, एवं अस्य मङ्गलपद्यस्य मीमांसा अस्ति। पुनः अन्ते यतोहि इदं पद्यमस्ति, किमपि वाक्यं यदि पद्यरूपेण स्थितं भवति तदा तत्र छन्दः अपि द्रष्टव्यं भवति। तन्नाम किं छन्दः अस्मिन् पद्ये अस्ति, तो अत्र एकं छन्दः अस्ति आर्या। तस्य आर्या छन्दसः गीति इत्येकः भेदः अस्ति। सः गीति इत्याख्यः आर्याभेदः अस्मिन् पद्ये अस्ति इति भवन्तः मनसि कुर्वन्तु। अस्तु, एतावता अलं मङ्गलपद्यस्य सामान्यमीमांसया। इदानीं वयं वृत्तिशास्त्रं गच्छामः। उपरि कुर्वन्तु। वृत्तिशास्त्रं, मङ्गलपद्यस्य वृत्तिः।
अस्तु अस्तु। इदानीं वृत्तिर्नाम का? वृत्तिर्नाम कारिकायां यः विषयः संक्षेपेण साररूपेण च उच्यते, तस्यैव विषयस्य विस्तारः वृत्तौ भवति। तत्र भवन्तः प्रत्येकम् अथवा भूयस्सु संस्कृत ग्रन्थेषु द्रष्टुं शक्नुवन्ति यत् एकं सूत्रं भवति अथवा एका कारिका भवति या स्थूलाक्षरैः उट्टङ्किता भवति पुस्तकेषु। तस्याः अधः, कारिकायाः अधः किञ्चित् बृहद्वाक्यं लिखितं भवति। तद्वाक्यं वृत्तिवाक्यं भवति। तत्र किं भवति, कारिकायाम् एव संक्षेपेण उक्तः विषयः वृत्तौ व्यासेन उच्यते, है ना, दीर्घतया, येन प्रमात्रीणां बोद्धुं सौकर्यं भवेत्। क्योंकि देखिए, कारिका जो होती है उसमें सीमा होती है विषय को कहने की, तो वहां पर सीमित शब्दों का प्रयोग किया जाता है। सूत्र में भी ऐसा होता है। लेकिन अब चूंकि उतने से ही तो समझ में आएगा नहीं विषय, है ना, पूर्वा पर भी बताना है, तो उस कारिका के विषय का ही विस्तार करने के लिए ग्रंथकर्ता वृत्ति लिखते हैं। जैसे आप लोग देखते हैं कौमुदी इत्यादि में, वृद्धिरेचि आदैच इत्यादिकं तत्र वृत्तिशास्त्रं भवति, है ना। सूत्रस्य एव व्यासः भवति वृत्तौ। अस्तु, इदानीं पश्यामः वृत्तिशास्त्रं। नियतिशक्त्या नियतरूपा किमस्ति? कारिकायां कविनिर्मितिः उक्ता, इदानीं तत् प्रतियोगिस्वरूपा ब्रह्मनिर्मितिः वृत्तौ उच्यते। कारिका में आपको कवि निर्मिति की विशेषताएं बताई। अभी वृत्तिशास्त्र में ब्रह्मा की जो निर्मिति है ना, जो उसके पैरेलल है, माने उसके समानांतर अभी बताई जा रही है। ऐसे समान तो नहीं है, क्योंकि ब्रह्मा की जो निर्मिति है उसमें कुछ न्यूनता है कवि कवि की निर्मिति की अपेक्षा, तो उससे हीन है वो। लेकिन वृत्तिशास्त्र में पहले ब्रह्मा की निर्मिति को बताएंगे और अंतिम में जाकर के बोलेंगे कि इस प्रकार की जो ब्रह्म निर्मिति होती है उससे विलक्षणा होती है कवि की निर्मिति। इसीलिए ऐसी निर्मिति का प्रकाशन करने वाली जो वाग्देवी सरस्वती है उसको मैं आचार्य मम्मट प्रणाम करता हूं, ऐसा एक अभिप्राय व्यक्त होगा मंगल पद्य का। तद्वयम पश्यामः। अस्तु, तो ब्रह्मा की निर्मिति कैसी होती है सबसे पहले तो समझ लीजिए। नियति शक्त्या नियत रूपा, हाँ, नियतेः अदृष्टस्य या शक्तिर्भवति, तया शक्तिया, अदृष्ट की शक्ति से ब्रह्मा की निर्मिति जो होती है वह नियत रूपा होती है, अर्थात उसमें आप भेद नहीं कर सकते। जैसे आपको कल बताया था ना कि सूर्य का उदय जो है वो नियति की शक्ति के द्वारा उसका नियम कर दिया गया है कि वह पूर्व में ही उसका उदय होगा, पश्चिम में ही उसका अस्त होगा। हाँ, पद्मगंधः पद्मादेव स्वीकर्तुं शक्यः उपादातुं शक्यः नहीं पद्मांतर पदार्थात्। इसी प्रकार से ब्रह्मा की निर्मिति में नियति की शक्ति के द्वारा कुछ नियम बना दिए गए हैं, जिनके कारण ब्रह्मा की निर्मिति को हम नियत रूपा कहते हैं। नियतम अर्थात निश्चितम, रूपम स्वरूपम यस्याह, सा नियत रूपा। तो ब्रह्मा की निर्मिति कैसी है? नियत रूपा। और कवि की निर्मिति कैसी है? तद्विलक्षणा। तद्विलक्षणा अर्थात अनियत रूपा। नाम ब्रह्म निर्मितौ यावन्तः नियमाः पालनीयाः भवन्ति तथा नियमानां पालनं कवि निर्मितौ न भवति। कवि निर्मितिर्मुक्ता भवति तादृशैः नियमैः। अस्तु, पुनः तत्र कः गुणः? सुखमात्र स्वरूपा अस्ति का कवि निर्मिति। अविनिर्मितिः। इयं च तत्र उच्यते सुख दुःख मोह स्वभावा, यतो हि इयं ब्रह्म निर्मितिः त्रिगुणात्मिका अस्ति सांख्य दर्शनानुसारं
तत्र त्रयाणां गुणानां ये परिणामाः सन्ति सुख दुःख मोहाः, अतः इयं निर्मितिः ब्रह्मनिर्मितिः सुख दुःख मोह स्वभावा अस्ति, मोहरूपा अस्ति। तथा कविनिर्मितिर्नास्ति, कविनिर्मितौ मोहः दुःखं च न भवतः, तत्र मात्रं सुखं भवति। अस्तु, पुनः परमाण्वाद्युपादान कर्मादि सहकारी कारण परतंत्रा भवति। हाँ, ब्रह्म ब्रह्म निर्मिति या अस्ति, तो आपको कल बताया था कि सांख्य दर्शन न्याय दर्शन के अनुसार और वैशेषिक दर्शन के अनुसार जो जगत है ना, वेदांतियों के अनुसार तो जगत का उपादान कारण ब्रह्म ही होता है, निमित्त कारण भी ब्रह्म ही होता है। लेकिन न्याय दर्शन और वैशेषिक दर्शन के अनुसार इस जगत का जो चराचर दृश्यमान है ना, इस जगत का उपादान जो कारण है ना, माने समवायी जो कारण है, यत् समवेतम कार्यम उत्पद्यते इति लक्षणमस्ति खलु, इसमें समवाय संबंध से रह करके कार्य उत्पन्न होता है, उसको हम समवायी कारण कहते हैं। ठीक है। तो तो उपादानादि कारण होते हैं, है ना, ब्रह्म निर्मिति के। तो ब्रह्म निर्मिति में उपादान कौन होता है? तो परमाणु होते हैं, बताया था ना आपको। ईश्वर इच्छा होती है कि सृष्टि हो, ईश्वर इच्छा से फिर क्या होता है, परमाणुओं में क्रिया होती है, स्पंदन होता है, छोटे छोटे परमाणु होते हैं, वे आपस में जुड़ने लगते हैं। ठीक है। तो परमाणुवाद उपादान, तो परमाणु हो गए उपादान, उनमें जो क्रिया हुई, कर्म जो हुआ ना, कर्म माने यहाँ पर क्रिया है ना, उनमें जो क्रिया हुई, वह क्रिया क्या होती है? निमित्त कारण होती है। ठीक है। परमाणु द्वय जो संयोग होता है उसको बोलते हैं असमवायी कारण। ठीक है। असमवायी कारण जो होता है वो गुण होता है हमेशा। तो आप जब न्याय शास्त्र पढ़ेंगे तब ये सब बातें आपको देखने को मिलेंगी। तो देखिए, जगत के प्रति, ब्रह्म निर्मिति के प्रति उपादान कारण क्या है? परमाणु। पृथ्वी आदि के परमाणु होते हैं, पता है आपको। सभी जो भूत द्रव्य हैं उनके परमाणु होते हैं, नित्य होते हैं वो। तो उन परमाणुओं में भगवत इच्छा से क्रिया होती है। तो परमाणु जो हैं वो उपादान कारण होते हैं, जगत के समवायी कारण होते हैं, और उनमें जो क्रिया हो रही है वो निमित्त है, उनका जो संयोग है वो असमवायी कारण है। इस प्रकार से समवायी, असमवायी, निमित्त, ये तीन जो कारणों के भेद हैं, एतानि कारणानि अपेक्षते का ब्रह्म निर्मिति ही, परंतु कवि निर्मिति ही तथा कारण समुदायम कारण कदम्बम नापेक्षते। इदमेव ब्रह्म निर्मित्यपेक्षया कवि निर्मितौ वैलक्षण्यमस्ति। अस्तु। हाँ, तो कर्मादि सहकारी का, सहकारी नाम निमित्त कारणम। अस्तु। कारण परतंत्रा अस्ति का ब्रह्म निर्मिति। एतानि सर्वाणि विशेषणानि ब्रह्म निर्मितेः सन्ति। तो एभिः ब्रह्म निर्मिति इदानीम् उच्यते। अन्ते च तस्याः निर्मितेः कविनिर्मितेः वैलक्षण्यं प्रतिपादयिष्यते कविना, ग्रन्थकर्त्रा। अस्तु। एतावता ब्रह्म निर्मितिः उच्यते। अतः नियतरूपा सुख दुःख मोह स्वभावा परमाण्वाद्युपादान सहकारी का कर्मादि सहकारी कारण परतंत्रा कास्ति ब्रह्म निर्मिति ही, न तो कवि निर्मिति। अस्तु। षड्रसा, पश्यन्तु, संख्याकृतमपि नौन्यमस्ति। ब्रह्म निर्मितौ कियन्तः रसाः सन्ति? षड्रसाः। कियन्तः रसाः सन्ति? केच ते? कश्चित् वक्तुं शक्नोति वा? वदतु। मधुराम्ल लवण कटु कषाय तिक्त भेद। अवश्यं, मधुराम्ल लवण कटुतिक्त कषाय। अस्तु। एते षड्रसाः ब्रह्म निर्मितौ सन्ति। कवि निर्मितौ कियन्तः रसाः सन्ति? नवरसाः। नवरसाः। अतः संख्यायां यदि पश्यामः तदापि ब्रह्म निर्मितौ रसमादाय नौन्यम् आगतम्, हीनत्वम् आगतम् कवि निर्मित्यपेक्षया। कवि निर्मितिः
उत्कृष्टा अस्ति, यतोहि तत्र नवरसाः सन्ति, अत्र च अल्पीयांसः रसाः सन्ति तदपेक्षया, अतः इयं तदपेक्षया अपकृष्टा अस्ति। अस्तु। पुनः ऐसा भी नहीं है, देखिए, एक तो संख्या में भी न्यूनता है, दूसरी बात ऐसा भी नहीं है यथा कवि निर्मितौ प्रत्येकं रसस्य आस्वादनं विरुचिकरं न भवति कियदपि लोकाः आस्वादयन्तु, श्रृंगारं वा आस्वादयन्तु, करुणम् आस्वादयन्तु, अ, शान्तम् आस्वादयन्तु, वीरं बीभत्सं यं कमपि रसं लोकाः आस्वादयन्तु, सहृदयलोकाः, तेषाम् आस्वादनं रसानां विरुचिं न उत्पादयति, परंतु ब्रह्मनिर्मितौ तथा नास्ति। ब्रह्मनिर्मितौ इच्छन्नपि यदि कश्चित् लोकः मधुरादि अन्यतमं रसं भुङ्क्ते, तर्हि तस्य उपभोगः एकस्यां मर्यादायां विरुचिम् उत्पादयिष्यत्येव। कभी ना कभी आपको उससे विरुचि हो ही जाएगी। तो इत्थं कविनिर्मितौ ये रसाः सन्ति ते न कुत्रापि विरुचिमुत्पादयन्ति आस्वादनेन, परन्तु ब्रह्मनिर्मितौ यावन्तः मधुराम्ललवणकटुतिक्तकषायाः सड्रसाः सन्ति, तेषाम् आस्वादः एकस्यां मर्यादायां प्राप्तायां विरुचिं जनयति, आस्वादयितुः मनसि। अस्तु। अतः इदमपि नौन्यं कविनिर्मित्यपेक्षया ब्रह्मनिर्मितेः अस्ति। अस्तु। अतः उच्यते न च हृद्यैव तैः, तैः एकं तु न्यूनाः रसाः सन्ति, अल्पीयांसः रसाः सन्ति, तथापि तैः इयं हृद्या नास्ति। चलिए कोई बात नहीं, अगर कम रस हैं, हाँ, तो कोई बात नहीं, किसी के मान लीजिए 5 पुत्र हैं, किसी के 2 ही पुत्र हैं, तो 2 पुत्र वाला व्यक्ति के पास बल जो है वो कम होगा, क्योंकि उसके पास संख्या में कम है पुत्र। लेकिन उसके 2 ही पुत्र ऐसे हैं, जो एक प्रधानमंत्री है और एक राष्ट्रपति है, तो किसी के 10 पुत्रों से भी अधिक उसके 2 पुत्र हैं। तो भले संख्या कृतम नौन्यम अस्ति, परंतु उत्कर्षः अस्ति। हाँ, अल्पीयसी संख्या अस्ति तथापि उत्कर्षः अस्ति, परंतु तथापि नास्ति अत्र ब्रह्मनिर्मितौ। एकं तु अल्पीयांसः रसाः, तथापि तैः षड्रसैः इयं ब्रह्मनिर्मितिः हृद्या नास्ति, मनोहरा नास्ति। ठीक है। एवं एतादृशी कास्ति ब्रह्मणः निर्मितिः, विधातुः निर्मितिः अस्ति, निर्मितिर्नाम निर्माणं, भावे तिन् प्रत्ययः अस्ति। अस्तु। मया ह्यपि निर्मितिशब्दस्य व्युत्पत्तिः उक्ता। तो एतादृशी, एतादृशी नाम नियतरूपा, एतादृशी नाम सुख दुःख मोह स्वभावा, एतादृशी नाम पन्वाण्वाद्युपादान कर्मादि सहकारी कारण परतंत्रा, अर्थात समवायी असमवायी निमित्तादि कारण परतंत्रा अस्ति ब्रह्म निर्मिति। पुनः षड् रसैः युक्ता अस्ति, पुनश्च तैः हृद्यापि नास्ति। एवं भूता या अस्ति ब्रह्म निर्मिति, ब्रह्मणः निर्माणम् एतद्विलक्षणा, एतस्याः ब्रह्मनिर्मितेः विलक्षणा अस्ति। का तो कविवाङ् निर्मितिः। तो ब्रह्मणः यावती निर्मितिरस्ति तावती निर्मितिः कवेर्नास्ति, यतोहि कवेर्निर्मिति वाग् रूपा अस्ति। कवि की निर्मिति में आपको पहाड़, नदियां, ये सब मिलेंगे, लेकिन शब्दमय मिलेंगे, है ना। उसकी वाणी में ही मिलेंगे। कहीं पर आपको पहाड़ चढ़ने के लिए नहीं मिलेगा, कहीं पर नदी स्नान के लिए नहीं मिलेगी। तो कवि की निर्मिति कैसी होती है? वाग रूपा होती है। इसीलिए उसको कैसे बोलते हैं? वांग निर्मिति। तो वांग निर्मिति शब्द में समास आपको कर्मधारय करना है, ठीक है। वाग एव निर्मिति ही वांग निर्मिति, है ना। वाचः निर्मिति ऐसा नहीं करना है, वाग एव निर्मिति ही वांग निर्मिति, ठीक है। तो कवे है या वाग्रूपा निर्मितिरस्ति, सा एतस्याः
ब्रह्मनिर्मितेः विलक्षणा अस्ति, विशिष्टस्वरूपा अस्ति। वह इस प्रकार की ब्रह्मा की जो निर्मिति है उससे विलक्षणा है। इदानीं वैलक्षण्यं भवन्तः निश्चिन्वन्तु। हाँ, चत्वारि वैलक्षण्यानि सन्ति। एकं प्रत्येकं छात्रः एकं वैलक्षण्यं वदतु कविनिर्मितेः। प्रथमं वैलक्षण्यं किमस्ति? कविनिर्मितौ किं विलक्षणं? ब्रह्मणः। ब्रह्मणः निर्मित्यपेक्षया कवेः निर्मितौ किं वैलक्षण्यमस्ति इति भवन्तः मङ्गलपद्ये यानि चत्वारि विशेषणानि सन्ति तानि तेषां प्रत्येकं विशेषणानां स्वरूपं दृष्ट्वा वक्तुं शक्नुवन्ति। वदन्तु। नियतकृत नियमरहिता। ब्रह्मनिर्मिति नियमरहिता अस्ति। अस्तु, एकं वैलक्षण्यं। द्वितीयं अनन्यपरतन्त्रा। अनन्यपरतन्त्रा अस्ति, अर्थात् उपादानादिकारणपरतन्त्रा इयं नास्ति, ब्रह्मनिर्मितीव। अस्तु, तृतीयं वैलक्षण्यं किमस्ति? नवरसरुचिरा। नवरसरुचिरा अस्ति। केवलं भोः विशेषणपदानां वाचनमेव कुर्वन्ति वा मनसि कुर्वन्ति? अवश्यं तत्र आस्पदं कुर्वन्तु। अस्तु, नवरसरुचिरा, नवसङ्ख्याकाः शृङ्गारादयः ये रसाः सन्ति तैः इयं मनोज्ञा अस्ति। अस्तु, अन्तिमं वैलक्षण्यं किमस्ति? ह्लादैकमयीम्। ह्लादैकमयत्व अस्ति। अस्तु, यद्यपि भवन्तः तथा वदन्ति, परन्तु यदा विशेषणं पृच्छ्यते केनचित् तदा तत्पदमेव न वक्तव्यं, भावप्रत्ययेन सह विशेषणशब्दस्य भावप्रत्ययेन सह निर्वचनं कर्तव्यं भवति। यथा रामः सुन्दरः, तर्हि रामे किं विशेषणम् अस्ति? सौन्दर्यरूपं। सौन्दर्यं विशेषणमस्ति, अथवा सुन्दरत्वं विशेषणमस्ति, सुन्दरता विशेषणमस्ति। सुन्दरः विशेषणमस्ति इति नास्ति, सुन्दरस्तु राम एव। तर्हि यदि अहं पृच्छामि कविनिर्मितौ किं वैलक्षण्यमस्ति, तर्हि नियमराहित्यरूपं। राहित्यमस्ति, नवरसरुचिरात्वमस्ति। तथैव रहिततायाः भावः। अवश्यं तथैव वक्तव्यम्। अस्तु, तर्हि वैलक्षण्यं विशेषणं यदि केनचित् पृच्छ्यते चेत् विशेषणपदेन सह भावप्रत्ययस्य योगं कृत्वा भवन्तः वदन्तु। अस्तु, विशेषणं नाम धर्मः, धर्मस्य निर्वचनं भावप्रत्ययेन भवति। अस्तु, तो एवम् एतद् विलक्षणा अस्ति कविवाङ्निर्मितिः। अत एव जयति, अस्मात् कारणात् जयति, यतोहि इयम् अस्माकं प्रत्यक्षविषया या अस्ति ब्रह्मनिर्मितिः, तदपेक्षया कवेः वाग्रूपा या निर्मितिरस्ति सा विलक्षणा अस्ति। इयं या ब्रह्मनिर्मितिरस्ति सा अस्माकं ज्ञानभूता सती अलौकिकम् आह्लादं न जनयति, परन्तु कवेः वाग्रूपा निर्मितिः या अस्ति सा अस्माकं ज्ञानभूता सती अलौकिकम् आस्वादं जनयति। अतः सा जयति। का जयति? भारती। कवेः निर्मितिं प्रकाशयन्ती सा भारती जयति। वाग्देवी या अस्ति, वाग्रूपा सरस्वती या अस्ति कवेः, सा जयति। जयति नाम इदानीं सः विषयः आयाति। मया उक्तम् इदं मङ्गलं नमस्कारात्मकं मङ्गलमस्ति, परन्तु कुत्रापि मुनित्रयं नमस्कृत्य इत्यादिवत्, अथवा नत्वा सरस्वतीं देवीम् इत्यादिवत् नमधातोः प्रयोगस्तु अत्र नास्ति। तर्हि कथं वयम् एतन् निश्चेतुं शक्नुमः यदिदं पद्यं नमस्कारात्मकमस्ति इति? तर्हि मया किमुक्तं तत्र? यद्यपि अत्र साक्षात् न उक्तम् आचार्येण, नमः पदस्य प्रयोगो न विहितः, तथापि वृत्तिशास्त्रस्य विमर्शेन वयं निश्चेष्यामः यत्
इदं पद्यं नमस्कारात्मकमस्ति। तो अत्र तम् अंशं मम्मटाचार्यः स्फोरयति। पश्यन्तु, जयति इत्यर्थेन च नमस्कार आक्षिप्यते। यद्यपि जी धातोः अर्थः जयः, उत्कर्ष प्रकाशनम, परंतु अत्र नमस्कारः तेन आक्षिप्यते। आक्षिप्यते नाम व्यञ्जनया बोध्यते। आक्षिप्यते नाम अर्थापत्ति प्रमाणेन बोध्यते इति नास्ति। इत्यस्माकं गुरूणां साग्रहं वचः अत्र भवति स्म। ते यदा अस्मान् पाठयन्ति स्म, ते बहुधा इमम् अंशं तथा व्याख्यान्ति स्म। आक्षिप्यते नाम व्यञ्जनया वृत्त्या बोध्यते, न तो अर्थापत्ति प्रमाणेन उत अन्येन केनापि प्रमाणेन। एवं नास्ति, व्यञ्जनया बोध्यते। यहाँ पर व्यंजना के द्वारा नमस्कार पदार्थ का ज्ञान होता है, जी धातु के द्वारा, जी धातु के प्रयोग के द्वारा। ठीक है। तत्र उच्यते हाँ, जयति इति क्रियापदस्य कः अर्थः? तर्हि व्यञ्जनया तस्य अर्थः अहं त्वां नमस्करोमि इति। पुनः नमस्कार पदार्थः कः? नमः पदार्थः कः? तो नमः पदार्थः तत्र मंजूषायां व्याकरणग्रन्थे आचार्य नागेशेन व्याक्रियते। स्वनिष्ठ अर्थात वक्तृनिष्ठ अपकृष्टत्व प्रकारक ज्ञानानुकूलः व्यापारः नमः पदार्थः। यदि कोई व्यक्ति किसी को नमस्कार कर रहा है तो वह जो प्रणम्य जन है ना, ऐसे तो हम बोल देते हैं किसी को भी नमस्कार, लेकिन नमस्कार करने का बहुत एक व्यापक अर्थ होता है। किसी को भी हम प्रणाम करते हैं तो वो प्रणाम नमः पदार्थ क्या होता है कि जब भी आप किसी को प्रणाम या नमस्कार कर रहे हैं तो आप ये व्यक्त कर रहे हैं, माने आपको ऐसा ज्ञान हो रहा है, उस ज्ञान के अनुकूल आप जो व्यापार कर रहे हैं ना, वो नमः पदार्थ है। तो वो ज्ञान क्या है? स्वनिष्ठ अपकृष्टत्व प्रकार ज्ञान है। भवदपेक्षया यह प्रणम्यः जनः यं भवान् प्रणमति तदपेक्षया अहम अपकृष्टः इति स्वनिष्ठ अपकृष्टत्व प्रकारक ज्ञानानुकूल व्यापारः नमः पदार्थः, कि मैं आपकी अपेक्षा अपकृष्ट हूं गुणादियों में, ज्ञानादि में, ऐसा अभिव्यक्त करने के लिए हम किसी को नमस्कार करते हैं। यह होता है नमः पदार्थ। तो अत्र कवेः वाग्रूपाया निर्मितिः अस्ति, भारतीया अस्ति। सा सर्वापेक्षया, सर्वापेक्षया नाम सर्वेषु आचार्य मम्मटोऽप्यागतः खलु। यदि सा सर्वापेक्षया उत्कृष्टा अस्ति चेत् मदपेक्षयापि अर्थात आचार्य मम्मटापेक्षयापि सा उत्कृष्टा अस्ति। अतः अहं तां प्रति, तां भारतीं प्रति प्रणतः अस्मि, नतः अस्मि। मैं उस भारती के प्रति प्रणत हूं इति लभ्यते, ऐसा हमको अर्थ का लाभ होता है। ठीक है। अब इस यह जो अर्थ है, व्यज्यमान जो अर्थ है ना, देखिए, काव्ये त्रयः ध्वनयः भवन्ति। त्रयः मुख्य रूपेण व्यङ्ग्यार्थाः भवन्ति। रसादिध्वनिः, अलङ्कारध्वनिः, वस्तुध्वनिश्च। वस्तुध्वनि नाम व्यज्यमानः अर्थः यदि कश्चित् शृङ्गारादिषु अन्यतमः रसः अस्ति चेत् सः रसादिध्वनिः अस्तु।
आदिशब्देन अत्र भाव रसाभास इत्येतेषां ग्रहणं भवति। तदस्माकं पाठे अग्रे आयास्यति, अतः तस्य विस्तारम् इह न कुर्मः। परन्तु एकः भवति रसादिध्वनिः, अर्थात यदि व्यंग्य होता हुआ अर्थ श्रृंगारादियों में से कोई एक है तो उसको हम कहेंगे अयम रसादिध्वनिः। रसादि द्वितीयः अलङ्कारध्वनिर्भवति। उपमादयः, उपमा, उत्प्रेक्षा, रूपकम्, अतिशयोक्तिः, विभावना इतीमे बहवः अर्थालङ्काराः सन्ति। शब्दालङ्कारेषु विद्यमानत्वसामर्थ्यं न भवति। तो यावन्तः अर्थालङ्काराः सन्ति, यदि तेषु अर्थालङ्कारेषु कश्चित् अन्यतमः अलङ्कारः व्यङ्ग्यो भवति तर्हि सः ध्वनिः अलङ्कारध्वनिरुच्यते। अस्तु, तत्र सर्वत्र अयं व्यङ्ग्यार्थः वाच्यापेक्षया प्रधानं भवतु इति अवश्यं तत्र निश्चयं कुर्वन्तु, तदा एव तत्र ध्वनित्वम् आयाति। व्यङ्ग्यस्य अप्राधान्ये ध्वनित्वं न आयाति। वाच्यापेक्षया यदा व्यङ्ग्यार्थः प्रधानं भवति तदा एव तेन तस्य काव्यस्य ध्वनित्वं सिद्ध्यति। अस्तु, तो प्रथमः ध्वनिः रसादिध्वनिः, द्वितीयः ध्वनिः अलङ्कारध्वनिः, अर्थात कोऽपि अलङ्कारः, अर्थालङ्कारः अथवा अर्थालङ्कारेषु उपमालङ्कारः, उत्प्रेक्षालङ्कारः, यः कोऽपि अलङ्कारः तत्र यदि व्यङ्ग्यो भवति चेत् तत्र अलङ्कारध्वनिः। तृतीयः ध्वनिरस्ति वस्तुध्वनिः, अर्थात् व्यज्यमानः अर्थः कश्चित् रसः नास्ति। अस्तु, शृङ्गारादिषु कश्चित् रसः नास्ति, तथैव अलङ्कारोऽपि कश्चित् नास्त्येव उपमादिषु अर्थालङ्कारेषु। तर्हि यः व्यज्यमानः अर्थः रसालङ्कारभिन्नो भवति स एव अर्थः वस्तुपदेन अस्माभिः अवधीयते। अस्तु, अभिधीयते। अस्तु, एवं त्रयः ध्वनयः भवन्ति। तर्हि अत्रापि वयं व्यङ्ग्यार्थस्य चर्चां कुर्मः खलु। अस्मिन्नपि पद्ये कश्चन व्यङ्ग्यार्थः स्फुटो भवति। तो अयं कथमः व्यङ्ग्यार्थः इति प्रश्नः भवति खलु। अयं रसादिरूपो वा अलङ्काररूपो वा उत वस्तुरूपो वा? हाँ, कथमः अयं व्यङ्ग्यार्थः? तदा अत्र भवन्तः एतत् निश्चिन्वन्तु। अत्र द्वौ व्यङ्ग्यार्थौ भवतः। एकः व्यङ्ग्यः भवति व्यतिरेकालङ्कारः। अस्तु, व्यतिरेकालङ्कारः, अतः एकः ध्वनिः अस्ति अत्र अस्मिन् मङ्गलपद्ये, व्यतिरेकालङ्कारध्वनिः। कः अस्ति? व्यतिरेकालङ्कारध्वनिः। अपरः अत्र भावध्वनिरस्ति, भावध्वनिः। इमौ द्वौ ध्वनि अत्र स्तः। अस्तु, इदानीं शृण्वन्तु कथमत्र गुरुजी, हाँ, किमिति? गुरुजी, व्यङ्ग्यार्थ अर्थात् किम्? किमिति? व्यङ्ग्यार्थ अर्थात् किम्? व्यङ्ग्यार्थो नाम यः अर्थः शब्दस्य शक्त्या नाम अविधया बुद्धो न भवति वाक्यार्थे, तथापि यस्य अर्थस्य ज्ञानं जायते सः अर्थः व्यङ्ग्यार्थः इति पदे व्यङ्ग्यार्थो भवति। अर्थात् शब्दस्य याः तिस्रः वृत्तयः सन्ति तासु यः अर्थः व्यञ्जनाख्यया वृत्तया उपस्थितो भवति सः व्यङ्ग्यार्थः। अस्तु, अस्तु, तर्हि इदानीं मीमांसां कुर्मः। कथमत्र व्यतिरेकालङ्कारध्वनिः, कथमत्र भावध्वनिः। आदौ अलङ्कारध्वनिं विचारयामः। को नाम व्यतिरेकालङ्कारः? अस्तु, व्यतिरेकालङ्कारस्तत्र भवति यत्र किमपि उपमानमस्ति
अस्तु चंद्रादिरूपम तदपेक्षया यदि उपमेये प्रस्तुते विषये आधिक्यं केनचित् विवक्ष्यते। अस्तु यथा पश्यन्तु उपमानं तद्भवति यदप्रस्तुतं भवति वस्तु, उपमेयं तद्भवति यत् प्रस्तुतं वस्तु भवति। यथा कश्चित् कविः नायिकायाः कस्याश्चित् वर्णनं चिकीर्षुः तस्याः वदनं नाम मुखं वर्णयति कविः, तदा तस्य मुखं वर्णयन् सः चंद्रेन साम्यं करोति, चंद्र के साथ उसकी समता दिखाता है। लेकिन ऐसा बोलता है कि देखो चंद्र में तो कलंक भी है, लेकिन तुम्हारा जो मुख है वो तो निष्कलंक है, अतः सुंदरी ते मुखम चंद्रम खेदयति, है ना, चंद्र को खिन्न कर रहा है, क्योंकि चंद्रमा के पास तो दाग है, तुम्हारे मुख में तो कोई दाग भी नहीं है। तो यहां पर देखिए क्या हुआ, तर्हि व्यतिरेकालंकारो नाम अत्र नायिकायाः वदनम् उपमेयमस्ति, यतोहि अत्र वृत्तान्तः नायिकायाः वदनस्य अस्ति। तं तथा नायिका वदनस्य वृत्तान्तं कश्चित् कविः करोति, तत्र उपमानमस्ति चन्द्रः, चन्द्रे कलङ्कः अस्ति, नायिकायाः वदने निष्कलङ्कत्वम् अस्ति, अतः उपमानस्य चन्द्रस्य अपेक्षया कुत्र आधिक्यम् आयातम्, उपमेये नायिकायाः मुखे। एवं यत्र उपमानापेक्षया उपमेयस्य उत्कर्षः भवति, आधिक्यं भवति, तत्र व्यतिरेकालंकारः भवति। अस्तु तथैव अत्र पश्यन्तु, उपमेयभूता अस्ति कवेः निर्मितिः, यतोहि अत्र कस्य वृत्तान्तः कस्य प्रसङ्गः अस्ति, कवेः निर्मितेः प्रसङ्गः अस्ति, यतोहि आचार्य मम्मटः काव्यस्य परामर्शकं काव्यस्य अविधायकं शास्त्रं चिकीर्षुः एतत् पद्यं लिखति, अतः कस्य प्रसङ्गः अस्ति, कविनिर्मितेः प्रसङ्गः अस्ति, अतः कविनिर्मितिः अत्र उपमेयभूता अस्ति, उपमेयमस्ति। तथैव ब्रह्मनिर्मितेः अत्र किमपि प्रकरणं नास्ति, न कोऽपि प्रसङ्गः ब्रह्मनिर्मितेः अत्र अस्ति, अतः ब्रह्मनिर्मितिः अत्र कविनिर्मितेः उपमानभूता अस्ति। अस्तु यया सह कविनिर्मितेः साम्यं भवति। अस्तु परन्तु केचन एवं भूताः गुणाः सन्ति येषां दृष्ट्या इयं कविनिर्मिति उपमेयरूपा कविनिर्मितिः उपमानभूतायाः ब्रह्मनिर्मितेः उत्कृष्टा अस्ति। कुछ ऐसी चीजें हैं, कुछ ऐसी गुण हैं जिनमें ये कवि की जो निर्मिति है काव्य रूपा, वह तिरस्कार करती है ब्रह्मा की निर्मिति का। वो बातें क्या क्या हैं, देखिए वहां पर आपको नियम में रहना पड़ता है ना, नियतिकृत नियमों में बद्ध है, ये ऐसी नहीं होती। वहां पर सुख भी है तो साथ में दुख भी है, कभी कभी मोह भी है, यहाँ पर ऐसा नहीं है। अत्र सुख मात्रमस्ति, तत्र कारण पारतंत्र्यमस्ति, उपादान सहकारी कारण पारतंत्र्यमस्ति, लेकिन यहाँ पर ऐसा कोई पारतंत्र्य कवि की निर्मिति में नहीं है। तत्र षड्रसाः सन्ति, संख्यायामपि न्यूनाः, इतोपि विरुचिम् उत्पादयन्ति, आस्वाद्यमानाः विरुचिम् उत्पादयन्ति, तथा इयं नास्ति। अत्र ये नवरसाः सन्ति तेषाम् उपभोगः तथा विरुचिं न उत्पादयति। अस्तु वृषम् आस्वाद्यमानापि इमे गुणाः, इमे रसाः, कविनिर्मितेः रसाः विरुचिं वैरुच्यं न जनयन्ति सहृदयानां मनस्सु, अतः इयं कवेर्निर्मितिः ब्रह्मनिर्मित्यपेक्षया आधिक्यमावहति।
अतः यत्र किमपि उपमेयम् उपमानापेक्षया आधिक्यं बिभ्रति तदा तत्र व्यतिरेकालङ्कारः भवति इत्येकः पक्षः। इदानीं द्वितीयमिदमस्ति, यदि अयं व्यतिरेकः उपमानापेक्षया उपमेयस्य आधिक्यरूपः व्यतिरेकः श्लोके पद्ये केनचित् पदेन उपात्तः भवतु, अगर इस व्यतिरेक को शब्द से कह दिया जाए तो ये व्यतिरेक अलंकार होगा सामान्य। अस्तु, परंतु यदि व्यतिरेकस्य वाचकं किमपि पदम् पद्ये नास्ति उपात्तं तर्हि अयं व्यतिरेकः व्यङ्ग्यो भवति। इदानीम् अहं पृच्छामि भवतः, अत्र पद्ये पश्यन्तु, न तु वृत्तौ, मङ्गलपद्ये किमपि पदं तादृशमस्ति वा येन ब्रह्मनिर्मितिः अविहिता भवति, ब्रह्मनिर्मितिः उक्ता भवति, किमपि तादृशं पदम् अस्ति वा? वदन्तु। नास्ति। ब्रह्मनिर्मितिः नोक्ता। न उक्ता, सर्वेपि भवन्तः शिरश्चालनेन निराकुर्वन्ति। नास्ति। अस्तु, तेन व्यतिरेकः उक्तस्तु नास्ति, तर्हि यः व्यतिरेकः उक्तः नास्ति तथापि अस्ति चेत् कथं तेन भाव्यं? व्यङ्ग्येन तेन भाव्यम्। व्यञ्जनया। अस्तु, अतः व्यञ्जनया तस्य व्यतिरेकस्य ज्ञानम् उपस्थितिर्भवति। अतः वयमत्र व्यवहरामः यदस्मिन् पद्ये व्यतिरेकालङ्कारः व्यङ्ग्यो भवति। व्यङ्ग्यो भवति नाम अस्मिन् पद्ये व्यतिरेकालङ्कारध्वनिरस्ति। अस्तु, इति एकः ध्वनिः। अपरः ध्वनिः कः उक्तः? भावध्वनिः। पश्यन्तु, भावध्वनिः तत्र भवति यत्र 33 व्यभिचारिभावाः साहित्ये प्रसिद्धाः सन्ति। निर्वेदग्लानिसङ्काख्याः इति भवन्तः चतुर्थोल्लासे अस्य ग्रन्थस्य ज्ञास्यन्ति। 33 व्यभिचारिभावाः उक्ताः सन्ति। तेषु 33 व्यभिचारिभावेषु कश्चित् व्यभिचारी भावः यदि व्यङ्ग्यो भवति प्रधानरूपेण तदा भावध्वनिर्भवति इत्येकः पक्षः। पुनः यदि रतिः, रतिस्तु व्यभिचारी भावः नास्ति, रतिस्तु स्थायी भावः अस्ति, परन्तु यदि रतिः कान्त अथवा कांता विषयिणी नास्ति, माने प्रेमी और प्रेमिका वाली यदि रति नहीं है, रति तो कई प्रकार की हो सकती है ना, पुत्र में माँ के प्रति रति होती है, माँ में पुत्र के लिए रति, रति माने प्रेम, है ना। हम सभी में अपने गुरु के प्रति रति होती है, गुरु में शिष्य के प्रति, हम सभी में अपने अपने आराध्य के प्रति रति होती है ना। तो गुरु आदि विषयक, गुरु, माता, पिता, आराध्य, इनके विषय में जो रति होती है वह भी क्या होती है, उसके व्यंग्य होने पर भी भावध्वनि ऐसा व्यवहार होता है। वहां पर श्रृंगार ऐसा व्यवहार नहीं होता। श्रृंगार व्यवहार तभी होता है जब रति नायक निष्ठ या तो नायिका की हो या नायिका में नायक की हो, अर्थात दो प्रेमियों की रति हो तो वो श्रृंगार होगी। लेकिन अगर किसी भक्त में अपने भगवान के लिए रति व्यक्त होती है तदा सा रतिः श्रृंगार पदवाच्या न भवति व्यज्यमाना, तदा सा भावध्वनि पदेन व्यपदिश्यते। अस्तु, तो अत्र पश्यन्तु, भारती विषयिणी रतिः, वाग्देवी विषयिणी रतिः आचार्य मम्मटे व्यक्ता भवति, व्यंग्य हो रही है। भाई कोई भी किसी को नमस्कार कब करेगा? जब उसके प्रति उसकी श्रद्धा होगी, है ना। यदा कश्चित् जनः कस्मिंश्चित् जनान्तरे श्रद्धां धत्ते तदा तस्मै तस्य प्रणामो भवति खलु, तदा तं सः प्रणमति। तो एवं आचार्य मम्मटोपि अत्र भारती विषयिणीं रतिं धरति इति व्यंग्यो भवति। अस्तु,
तो यहाँ पर वाग्देवी सरस्वती के विषय में जो रति है वो व्यंग्य हो रही है आचार्य मम्मट में, इसीलिए भावध्वनि अपि अत्र अस्ति। एवमत्र द्वौ ध्वनि स्तः अस्तु त्रिषु अलङ्कारध्वनिरपि अस्ति, भावध्वनि अपि अस्ति। भावध्वनेः तत्र संग्रहः रसादिध्वनौ मन्तव्यः। अस्तु, भवन्तः त्रीन् ध्वनीन् अलिखन् खलु? रसादिध्वनिः, अलङ्कारादि अलङ्कारध्वनिः, वस्तुध्वनिश्च। तर्हि मया उक्तः भावध्वनिः। तर्हि प्रश्नः भवति खलु कि भवता ये ध्वनयः लेखापिताः, तत्र त्रिषु ध्वनिषु अस्य ध्वनेस्तु नाम नास्ति। तो इदानीम् उच्यते भावध्वनेः अन्तर्भावः रसादिध्वनौ अस्ति। अस्तु, रस आदि, आदिपदेन कस्य ग्रहणम्? एतदपि लिखन्तु, इदं प्रायः आयास्यति अग्रेपि। अहं वदामि, तानि नामानि भवन्तः लिखन्तु, आदिपदेन केषां ग्रहणं भवति। अस्तु, रसस्य ग्रहणं तु तस्य वाचकेनैव जातम्। आदिपदेन इदानीं लिखन्तु भावः। प्रथमं भावः, भावः द्वितीयः रसाभासः, भावाभासः, भावोदयः, भावशान्तिः, अथवा भावशान्तिः क्रमः कश्चित् इतस्ततः भवितुमर्हति। भावोदयः, भावोदयः जातः वा? भावोदयः जातः, भावशान्तिः, भावसन्धिः, भावसन्धिः, भावशबलता च। इतीमे सप्तपदार्थाः रसादिध्वनिः इत्यत्र आदिपदेन सङ्गृह्यन्ते। अस्तु, इदानीं गणयन्तु, कियन्तः सञ्जाताः? अष्टौ सञ्जाताः प्रायः, रसमादाय अष्टौ। रस, भाव, रसाभास, भावाभास, भावोदयः भावशान्ति भावसन्धि भावक्षवलता। तर्हि आदिपदेन रसातिरिक्तानां सप्तानां ग्रहणं भवति। अस्तु, तो अत्र आगतः खलु भाव, तो भावध्वनिः। अस्तु, तो एवमत्र ध्वनिद्वयम् अस्ति। इदानीं वयम् अग्रे गच्छामः। जयति इत्यर्थेन च नमस्कार आक्षिप्यते इति तां प्रति अस्मि प्रणतः। तामर्थात् भारतीं प्रति अहम् आचार्य मम्मटः प्रणतः अस्मि इति लभ्यते, इति प्राप्यते। केन प्राप्यते? केन व्यापारेण? व्यंजनया। अस्तु, क्योंकि ऐसा लिखा तो है नहीं पद्य में आचार्य मम्मट ने, लेकिन फिर भी बता रहे हैं ना, इस प्रकार से ज्ञान होता है। तो वो ज्ञान किससे होगा? जब कहीं पर किसी वाक्य की अविधा किसी अर्थ को नहीं बताती है, फिर भी उस अर्थ का ज्ञान हो रहा है, तो उस अर्थ का ज्ञान किस शब्द के व्यापार से होगा? व्यंजना से होगा। भवत्सु यदि कश्चित् छात्रः, इयं कक्षा अस्माकं चतुर्वादनात् प्रारभ्यते अस्माभिः, भवत्सु यदि कश्चित् पादो न पञ्चवादने आयाति, तर्हि अहं तस्मै कथयामि, अयि भोः, भवान् तु बहु शीघ्रमागतः। तर्हि भवान् बहु शीघ्रमागतः इति वाक्यस्य अर्थः अविधया न कर्तुं शक्यते। यतोहि सः छात्रस्तु विलम्बेन आगतः खलु। 45 निमेषाणां विलम्बेन प्राप्तः कक्षायाम्। अतस्तस्मै तादृशाय बालकाय भवान् शीघ्रमागतः इति व्यवहारः अभिधया न उपपद्यते, बाधितः अस्ति। तदा व्यञ्जनया अयमर्थः आयास्यति, आदौ लक्षणा आयास्यति, लक्षणया अयमर्थो आयास्यति, यत् विपरीतलक्षणया यद् भवान् बहु विलम्बेन आगतः, तदा व्यञ्जनया अयमर्थो आयास्यति, यत् इतः परं कक्षायां निमेषस्यापि विलम्बो मा भूत्। अस्तु, तो अब ये बात बोली तो नहीं गुरुजी ने कि आज के बाद कक्षा में 1 मिनट का भी विलंब नहीं होना चाहिए, लेकिन समझ में आ जाती है ना आप लोगों को कि नहीं आती? आती है कि नहीं?
इसी को जी बोलते हैं व्यंजना। अजय। हाँ, इयमेव व्यञ्जना अस्ति यत्र यस्य अर्थस्य वाचकं पदं किमपि वाक्ये न भवति तथापि बोद्धा प्रमिणोति तमर्थम्। अस्तु, तमर्थं जानाति। अस्तु, अग्रे गच्छामः। इहाविधेयम् उक्त्वा सप्रयोजनम् इत्याह। अग्रे एतत् पुस्तकं यदस्ति PDF तत् किञ्चित् अग्रे करोतु। इह अविधेयम् उक्त्वा सप्रयोजनम् इत्याह। इह अर्थात अस्मिन् ग्रंथे, काव्य प्रकाशाख्ये ग्रंथे अविधेयम् सप्रयोजनम् इत्याह। कस्यापि संस्कृतग्रन्थस्य चत्वारः अनुबन्धाः भवन्ति। भवन्तः जानन्ति वा अनुबन्धान्? आम् संबंध अधिकारी से विषय से प्रयोजन विनानुबंधम ग्रंथादौ मंगलम नैव शस्यते। साधु, अतीव साधु। तत्र चत्वारः अनुबन्धाः कमपि ग्रन्थं पाठकस्य समीपमानयन्ति। यदि सरलभाषायां वयं वदामः तर्हि एते चत्वारः ये सन्ति पदार्थाः ते कमपि ग्रन्थं पाठकस्य रुचि विषयं कुर्वन्ति। तेषां ज्ञानं यद्भवति खलु अनुबध्नाति, है ना? अनुपश्चात् बध्नाति। कं बध्नाति? पाठकं बध्नाति। किमर्थं बध्नाति? ग्रन्थं पठितुं। तर्हि के ते चत्वारः पदार्थाः सन्ति येषां ज्ञानं प्रमातारं पाठकं बध्नाति। यद् भवान् इमं ग्रन्थं पठतु, आप ये ग्रंथ पढ़ें, ऐसा ऐसा कौन बांधता है पाठक को, किसका ज्ञान बांधता है? तो वो चार पदार्थ हैं: विषय, संबंध, अधिकारी, प्रयोजन। ठीक है? एक तो विषय क्या है, एक संबंध क्या है उस ग्रंथ का विषय के साथ, और प्रयोजन क्या है, क्योंकि पता चले ग्रंथ तो पूरा पढ़ लिया लेकिन प्राप्त तो कुछ नहीं हुआ, है ना? न मंदोपि प्रयोजनमनुद्दिश्य न मंदोपि प्रवर्तते। मंद व्यक्ति भी जो होता है ना, जिसको आप कहते हैं कि ये तो पागल है, इसको तो अपने हित का अहित का कोई भान नहीं है, वो व्यक्ति भी किसी भी कार्य में तब तक प्रवृत्त नहीं होता जब तक उसको कोई प्रयोजन का लाभ न हो। आप कहेंगे कि नहीं, वो हमने देखा है, कदाचित सह पाषाणं प्रक्षिपति, तत्र पाषाणक्षेपणे, पाषाणखण्डस्य क्षेपणे किं प्रयोजनं तस्य सिद्ध्यति? अस्माकं दृष्ट्या यदि पश्यामः तदा तस्य किमपि प्रयोजनं न सिद्ध्यति, परन्तु तस्यां क्रियायां, पाषाणानां क्षेपणक्रियायामपि सः मन्दो जनः, मूढः जनः आनन्दं लभते। अतः आनन्दलाभस्तत्र प्रयोजनमस्ति इति कृत्वा इदमुच्यते यत् न मन्दोपि प्रयोजनम् अनुद्दिश्य न मन्दोपि प्रवर्तते इति। अस्तु, तर्हि अत्रापि किमपि प्रयोजनम् अस्ति। आदौ इदं भवन्तः निश्चिन्वन्तु, अभिधेयं नाम किम्? अस्तु, अभिधेयं नाम अभिधातुं योग्यं यः अस्ति। तो अभिधेयं नाम वक्तव्यम्। अभिउपसर्गपूर्वक धा धातोः अर्थः भवति कथनम्, है ना? बोलते हैं ना अभिधानम, है ना? अभिधत्ते अर्थात कथयति। तो अभिउपसर्ग पूर्वक धा धातु जो है उसका अर्थ होता है कथन। ठीक है? तो यहां पर, अब यहां पर भी क्या है, उस धा धातु से यत प्रत्यय है। ठीक है? जो कृत्य प्रत्यय है, अर्हता को बताता है। तो अविधेय माने कहने योग्य। अविधेयम नाम अविधातुम योग्यम, वक्तुम योग्यम। तो अगर हम
काव्य प्रकाश की बात करें तो काव्य प्रकाश ग्रंथ में अविधेय पदार्थ कौन हो सकता है? काव्य प्रकाश किसकी परिभाषा बताता है? तो काव्य की। किसकी परिभाषा बताता है? काव्य की। तदा काव्य प्रकाशस्य अविधेयं किमस्ति? काव्यम्। अस्तु, तो तत्काव्यं सप्रयोजनम निष्प्रयोजनम वा? पहले ये तो बताइए, अगर पता चले विषय तो आपका है काव्य, लेकिन कोई उस विषय के ज्ञान का कोई प्रयोजन है कि नहीं? पता चले हमने ज्ञान तो कर लिया पूरे काव्य शास्त्र का और उससे काव्य का भी परिचय हमको मिल गया, परंतु सति काव्य परिचये कः लाभः अस्माकं पाठकानां? तो काव्यम अभिधेयम नाम काव्यम इह सप्रयोजनम अस्ति इति अस्मात् कारणात् इत्यर्थकम अस्माद् इत्यर्थकम अत्र अव्ययपदं प्रयुङ्क्ते ग्रंथकारः। इत्यस्मात् कारणात् आह, पाठक को ये भ्रम न होवे। और देखो, सबसे पहले पहला ही जो ग्रंथ है, अब तक तो मंगल पद्य की मीमांसा की, लेकिन ग्रंथस्य साक्षात् आरंभम कथम करोति ग्रंथकारः? प्रयोजन निरूपणेन। भैया, आप जो पढ़ने जा रहे हो उसके पढ़ने से आपको निश्चित ही लाभ होने वाला है। अस्य काव्यस्य ज्ञानम युष्माकं लाभाय संपत्स्यते इति सप्रयोजनमस्ति अस्य विषयस्य ज्ञानं भवतां कृते इति कृत्वा आदौ सर्वादौ अनुबन्धचतुष्टये प्रयोजनस्य निरूपणम् अत्र आचार्यमठः करोति। अस्तु, तो इह अर्थात् काव्यप्रकाशाख्ये ग्रन्थे अविधेयं काव्यं सप्रयोजनम् अस्ति इति कृत्वा काव्यस्य प्रयोजनम् आह, काव्यस्य फलम् आह। अस्ति वा कालः युष्माकम् इतोपि पठितुम्? शुभः अस्तु, शुभः करिष्यामि। तर्हि अस्तु अस्तु, तर्हि अद्य एतावता एव अलं पाठेन श्वः अस्माकं पाठः काव्यस्य यानि प्रयोजनानि सन्ति तेषां विषये वर्तिष्यते। अस्तु।